सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। सर्वः सर्वमपि कर्तुं सज्जः स्यात्। ईश्वरचन्द्रविद्यासागरः समयपालनविषये बद्धादरः। स्वयं समयपालनं व्रतरूपेण कुर्वन् सः अपेक्षते स्म। अन्ये अपि तथैव आचरेयुः इति। अतः सः येषु कार्यक्रमेषु भागं वहेत् तेषु कार्यक्रमेषु समयपालनविषये विशेषादरः दर्शयते स्म। अथ कदाचित् एकस्यां सभायां तेन अध्यक्षता निर्वोढव्या आसीत्। किञ्चित् पूर्वमेव सः सभास्थानं गतवान्। तत्र सभामण्डपात् बहिः सर्वे स्थिताः आसन्। आयोजकाः चिन्ताक्रान्ताः दृश्यन्ते स्म। ईश्वरचन्द्रवर्यः आयोजकान् अपृच्छत्, किं कापि समस्या अस्ति इति। तदा आयोजकेषु अन्यतमः अवदत्, आम्, स्वच्छताकर्मकराः इतोपि न आगताः एव। सभाभवने आसन्देषु च धूलिः दृश्यते। तत्र उपवेष्टुं नार्हन्ति जनाः। अतः सर्वे बहिः एव स्थिताः सन्ति इति। एतत् श्रुतवान् ईश्वरचन्द्रवर्यः झटिति एव सम्मार्जनीं स्वीकृत्य स्वच्छताकार्ये उद्युक्तः अभवत्। एतद् दृष्ट्वा लज्जिताः आयोजकाः अपि स्वयं स्वच्छतायां मग्नाः अभवन्। अतः अल्पे एव काले सभाभवनं स्वच्छं जातम्। यथासमयं सभा आरब्धा। अध्यक्षत्वेन भाषमाणः ईश्वरचन्द्रवर्यः अवदत्, अस्माभिः सर्वैः स्वावलम्बिभिः भवितव्यम्। राष्ट्रमपि स्वावलम्बी एव भवेत्। अन्येषाम् आगमनम् अनागमनं वा अवलम्ब्य अस्मदीयं कार्यं न तिष्ठेत्। अद्यतनघटनामेव पश्यता। केचन स्वच्छताकर्मकराः न आगताः। आगमनविषये तेषां सूचना स्पष्टा न स्यात्। अथवा तैः अन्यः कोऽपि क्लेशः सम्प्राप्तः स्यात्। किम् एतदर्थं कार्यक्रमारम्भे विलम्बः क्रियेत? अथवा तेषाम् अनागमनात् कार्यक्रमः किं व्याक्षिप्येत? एवं कदापि न स्यात्। कार्यक्रमाय बहवः उपस्थिताः सन्ति। तेषां समयः व्यर्थः न स्यात्। एकस्य क्षणस्यापि किं व्यर्थता न भवेत्। वयं स्वावलम्बिनः स्याम। सर्वविधमपि कार्यं कर्तुं वयं सर्वदा सज्जाः स्याम। कार्येन किमपि क्षुल्लकं महत्वोपेतं वा सर्वः अपि सर्वविधमपि कार्यं कर्तुं मनसः सज्जतां कुर्यात् इति।